शांतं शाश्वतमप्रमेयमनघं निर्वाण शांतिप्रदम् ब्रह्मा शंभु फणीन्द्र सेव्य मनिषं वेदांत वेद्यं विभुं रामाख्यं जगदीश्वरं सुरगुरुं माया मनुष्यं हरिं वन्देऽहं करुणाकरं रघुवरं भूपाल चूडामणिं। नमस्कारः। विजयादशमी पर्वणः भवद्भ्यः समेभ्यः अपि दर्शकेभ्यः शुभकामनाः। सतां संगतेः आश्रयेण परं वीरता संपूजकं शौर्य प्रदर्शकं असत्य कार्यध्वंसकं च एतद् विजयादशमी पर्व अस्मान् जीवने सत्यसन्धारणं शिक्षयति। समुचितमेव। तावत् कार्यक्रम समारंभकम् अद्यतनं सुभाषितमपि सत्यधर्माय दृष्टये सतां संगति समाश्रयणम् एव उपदिशति। दर्शकाः श्रूयन्तां सुभाषितम्। साधूनां दर्शनं पुण्यं तीर्थभूता हि साधवः कालेन फलते तीर्थं सद्यः साधु समागमः। संत महात्माओं के दर्शन मात्र से ही पुण्य फल की प्राप्ति होती है, क्योंकि संत महात्मा तीर्थ के समान पवित्र होते हैं। तीर्थ का सुपरिणाम तो संभवतः समय आने पर प्राप्त होता है, किंतु संतों की सद्गति का सुपरिणाम तुरंत ही प्राप्त हो जाता है। The saints are pure like sacred places. Hence, their contact is considered highly auspicious. Pilgrimage to holy places may yield results over time, but being amidst saints bestows immediate blessings. सुभाषितेन सज्जन संगति माहात्म्यं समीक्ष्य देश विदेशेषु च समाचर्यमाणानां गतिविधीनाम् अपि भवति महती भूमिका। एतदर्थं तु एव अस्माकम् अग्रिमः प्रवाही वार्ताक्रमः अत्र सुनियतः अस्ति। समीक्षकाः गतसप्ताहावधौ समाचरिताः संकलिताः च प्रमुखगतिविधयः साम्प्रतं प्रसार्यन्ते। प्रधानमन्त्री नरेन्द्र मोदी लाओ पीडीआर इत्यत्र नवदशे पूर्वैष्या शिखर सम्मेलने भागं गृहीतवान्। एतस्मिन् अवसरे प्रधानमन्त्री मोदी ग्लोबल साउथ इत्यत्र संघर्षाणां गभीरप्रभावं प्रकाशितवान्। अथ उक्तवान् यत् विश्वे संघर्षाणां शान्तिपूर्णरीत्या समाधानाय मानवीय दृष्टिकोणाधारितः संवादः कूटनीतिमार्गः च स्वीकरणीये। विधानसभा निर्वाचनेषु हरियाणा राज्ये अजस्रं तृतीयवारं भाजपा इत्येतस्य दलस्य जयः। निर्वाचने 48 विधानसभासनेषु भाजपा दलेन विजयः अवाप्तः। जम्मू कश्मीर विशिष्टानुच्छेदस्य अपाकरणानन्तरं समाचरिते विधानसभा निर्वाचने नेशनल कॉन्फरेंस इति संयुतिः 49 आसनानि विजितवती। नेशनल कॉन्फरेंस इति दलस्य प्रमुखः डॉक्टर फारूक अब्दुल्ला इत्येषः कथितवान् यत् प्रदेशे अग्रिमः मुख्यमन्त्री उमर अब्दुल्ला इत्येषः एव भविष्यति। मुख्यमंत्री योगी आदित्यनाथ प्रयागराजस्थले आयोक्ष्यमाणाय आगामिने महाकुंभाय प्रतीकचिह्नम् अनावृतवान्। सहैव असौ वेबफलकम् अथ तन्त्रांशम् इत्येते अपि लोकार्पितवान्। सहैव मुख्यमंत्री योगी आदित्यनाथः 25-उत्तर-2000तमे वर्षे आयोक्ष्यमाणस्य महाकुंभस्य सज्जता विषये समीक्षोपवेशनमपि तत्र कृतवान्। नवदिल्ल्याम् आयोजिते राष्ट्रिय चलचित्र पुरस्कार समारोहे मिथुन चक्रवर्ती इत्येतस्मै दादा साहेब फाल्के पुरस्कारः प्रदत्तं गतः। एतस्मिन् अवसरे मिथुन चक्रवर्ती इत्यसौ चलचित्र जगता सम्बद्धान् अनुभवान् विज्ञापितवान्। न्यूजीलैंड दलविरुद्धं त्रिस्पर्धात्मिकायै श्रृंखलायै 15 सदस्यीय भारतीय दलस्य जाता घोषणा। जसप्रीत बुमराहः उपदलनायकत्वेन घोषितः। नागपुरे स्थिते राष्ट्रिय स्वयंसेवक संघस्य मुख्यालये विजयादशमी पर्व आमानितं गतम्। अत्रावसरे संघ प्रमुखः डॉक्टर मोहन भागवतः शस्त्रपूजनं कृतवान्। अवधेयं यत् राष्ट्रिय स्वयंसेवक संघाय दिनमिदम् अतीव महत्वपूर्णम् अस्ति, यतोहि एतस्मिन्नेव दिने राष्ट्रिय स्वयंसेवक संघस्य स्थापना सञ्जाता आसीत्। प्रवाहि वार्ताभिः स्पष्टमिदं यत् सहस्रवर्षपुरातनस्य साहित्यस्य संरक्षणदिशि साम्प्रतमपि आवश्यकाः पदक्रमाः उत्थाप्यन्ते। जानाति किमर्थम्? अहं तु जानामि। दर्शकाः तावत् सूचनीयाः।
दर्शकाः सहस्रवर्षपुरातनग्रन्थेषु उपवर्णिताः उपदेशाः विविधविषयाः च सन्ति वर्तमानसमये अपि तथैव आश्रयणीयाः। अत एव तु केन्द्रप्रशासनेन नातिचिरमेव गृहीतः भाषासाहित्यसंरक्षणपरः बृहत्तमः निर्णयः। तावत् इतोधिकं ज्ञातुं पश्यन्तु शास्त्रीयभाषात्वेन घोषितं पाली प्राकृतभाषासाहित्याधारितं वृत्तविशेषम् एतम्। मनोभावाभिव्यक्तेः सुदृढसाधनसाधिका अथ साहित्यसंरक्षिका हि भवति भाषा। अनेकासु भाषासु अन्यतमं विशालसाहित्यसम्भृतं पाली प्राकृतेति भाषाद्वयमपि अस्ति प्राचीनकालतः एव जनभाषात्वेन अथ समृद्धसाहित्यसम्पोषकत्वेन सुविख्यातम्। पाली प्राकृतेति भाषाद्वये अपि लिखितं समृद्धं साहित्यशास्त्र संरक्षण संवर्धनं विचिन्त्यैव केन्द्रप्रशासनेन एतत् प्राचीनभाषाद्वयमपि शास्त्रीयभाषात्वेन संघोषितम्। बहुत बड़ा फैसला लिया गया है। मराठी, पाली, प्राकृत, असमीज और बंगाली, इन 5 लैंग्वेजेस को क्लासिकल लैंग्वेजेस का दर्जा दिया गया है। भारतीयार्य भाषा परिवारस्य अंतर्गतं पाली प्राकृत भाषा द्वयं प्राचीनतमासु भाषासु परिगण्यते। तावत् प्रकृत्या स्वभावेन सिद्धं प्राकृतं, प्रकृतीनां जनसाधारण जनानाम् इदम् इति प्राकृतम्। प्राकृत भाषा अति प्राचीना भाषा अस्ति। तीर्थंकर भगवान् महावीरः महात्मा बुद्धः च अस्यां लोकप्रिय भाषायां प्रचारं कृतवन्तौ आस्ताम्। अद्यत्वे जैन तीर्थंकर भगवतः तीर्थंकर महावीरस्य 12 प्राकृत भाषायाम् अस्ति। बुद्धवचनं पाली भाषायां च उपलभ्यन्ते। ये 2,000 वर्षाः पुराणाः सन्ति। सम्राट अशोकस्य कलिंग नरेश खारवेलस्य च शिलालेखाः प्राकृत भाषायाम् अपि सन्ति। ये समान रूपेण प्राचीनाः सन्ति। एतदनु प्राकृत भाषा तदीयं विपुल साहित्यमपि जनसामान्य संस्कृत्या अस्ति समृद्धमिति सिद्धमेव। जैन तीर्थंकरादिभिः तदीयानुयायिभिः च सम्पोषितं दार्शनिकं कथात्मकं चानेकविधं साहित्यं काव्यनाटकस्तोत्रोपन्यासादयः ग्रन्थाः अपि प्राकृत भाषायामेव सन्ति उपनिबद्धाः। तावत् पाली भाषायां संरचितेन धर्मदर्शन साहित्य लौकिक परंपरा संभृतेन साहित्येन अपि संस्कृतिः नूनं हि परिपालिता। वस्तुतः बुद्धवचनानां पालनकारणेनैव पालीति अस्ति सिद्धा। तावत् पाली भाषायामेव लिखितः भगवतः बुद्धस्य उपदेशसंग्राहकः त्रिपिटक इत्याख्यः प्राचीनतमः प्रामाणिकः च प्रमुख बौद्ध धर्म ग्रन्थः पाली भाषायामेव अस्ति उपनिबद्धः। ब्राह्मी लिप्यां पाली प्राकृत भाषयोः लिखिताः जैन बौद्ध धर्म सम्बद्धाः उपदेशाः प्राचीन शिलालेखेषु साम्प्रतमपि अवलोक्यन्ते इति द्वयोः भाषयोः जनभाषात्वं परिपोषयति। संस्कृतेन समं साम्यं भजमाने पाली प्राकृत इति भाषाद्वये लिखिताः मानव मूल्य नैतिकादर्श शिक्षा संभृताः उपदेशाः वर्तमान समये अपि निश्चयेन जनजीवनं सम्प्रेरयन्ति। वार्तावली वृत्तं डीडी न्यूज़। अभिव्यक्तेः साधिका भाषा एव भवति साहित्य संवर्धिका अथ संस्कृति संसाधिका अपि। निश्चयेन ज्ञानविज्ञान सम्पोषिका हि भवति भाषा। अस्तु, इदानीम् अग्रे सरामः अथ तृतीया प्रभागं प्रस्तुमः। वीक्षकाः, साक्षात् कार्यक्रमे अद्य पाली भाषायां लिखिते साहित्य विषये अथ संस्कृतेन समं पाली भाषायाः महत्त्वं प्रतिपादयितुं विराजते पाली भाषायाः विद्वान् वरिष्ठाचार्यः डॉक्टर प्रफुल्ल गढपालः।
आचार्यवर्य, वार्तावली कार्यक्रमे भवतां हार्दं स्वागतमस्तु। नमो नमः। नमस्कारः। भवद्भिः वार्तावली कार्यक्रमे अहम् आहूतः अस्मि, तस्मात् अहं बहून् धन्यवादान् प्रकटयामि। आचार्यवर्य, सर्वादौ अहं प्रष्टुमिच्छामि यत् पाली प्राकृत भाषायोः शास्त्रीयभाषात्वेन प्रतिष्ठापना जाता। कथम् अनुभूयते भवता? प्रशासनेन कृतस्य एतस्य कार्यस्थ पाली विद्वत् समाजे का नाम प्रतिक्रिया वर्तते? सर्वेपि पाली भाषा अध्येतारः पुनः प्राकृत भाषा अध्येतारः भारतसर्वकारस्य विशेषतः प्रधानमन्त्रिणः श्री नरेन्द्र मोदी महोदयस्य बहु एतस्य कार्यं प्रति बहु उत्साहिनः सन्ति, धन्यवादान् च प्रकटयन्तः सन्ति, कृतज्ञतां च ज्ञापयन्तः सन्ति सर्वेपि। एतत् सर्वं ज्ञात्वा अहं तु व्यक्तिगतरूपेण अत्यन्तं प्रसन्नतां प्रकटयामि, बहु प्रसन्नः अस्मि। विद्वत् समाजः प्रसन्नः अस्ति अद्य एतत् सर्वं दृष्ट्वा ज्ञात्वा च। आचार्यवर्य, पाली प्राकृतयोः शास्त्रीयभाषात्वेन प्रतिष्ठापनस्य इतिहासः कीदृशः आसीत्, अथ च कथं वा इदं सिद्धम्? वस्तुतः पाली प्राकृत उभयपि भाषे शास्त्रीभाषे वर्तेते। सर्वकारः अपि एते भाषे शास्त्रीभाषे स्तः इति स्वीकरोति, किन्तु एतयोः भाषयोः इदानीं यावत् शास्त्रीभाषात्वेन तत्र प्रकाशनं स्वीकरणं न जातमासीत्। इदानीं सर्वकारेण एतत् सर्वं स्वीकृतमस्ति यत् ये उभयपि भाषे शास्त्रीयभाषे वर्तेते इति। अधुना भारते एतस्मिन् काले बहवः प्रयासाः जाताः सन्ति। सामाजिकाः अपि इदानीं पालिं पठितुं वाञ्छन्ति, यतोहि इदानीं विपश्यना विद्यायाः विपश्यना साधनायाः प्रसारः जायमानः अस्ति सम्पूर्णेऽपि विश्वे। तेन ये जनाः विपश्यनां साधनां कुर्वन्ति ते इच्छन्ति यत् भगवतो बुद्धस्य शिक्षा अपि ते पठन्तु इति। तस्मात् पाली भाषायाः बहु जिज्ञासा, पाली भाषां प्रति तेषां जिज्ञासा वर्धिता वर्तते। आचार्यवर्य, मम अग्रिमः प्रश्नः अस्ति यत् इयं भाषा तु संस्कृतेन अत्यधिकं साम्यं भजते। कः अत्र हेतुः? पाली शिक्षणे अस्य कः लाभः अस्ति? वस्तुतः संस्कृतेन सह पाली भाषायाः साम्यम् अत्यन्तं वर्तते। भवन्तः यदि पाली त्रिपिटकस्य अध्ययनं कुर्वन्ति चेत् स्पष्टरूपेण ज्ञास्यन्ति यत् अस्माकं या वैदिकी संस्कृतभाषा अस्ति, वैदिकसंस्कृतम् अस्ति, तेन सह अस्माकं त्रिपिटकस्य ग्रन्थानां बहु साम्यं वर्तते, बहुत्र साम्यं वर्तते। भवन्तः यदि सुत्तनिपात नामकस्य ग्रन्थस्य अध्ययनं कुर्वन्ति, तत्र बहवः वैदिकसंस्कृतस्य छान्दस् भाषायाः प्रयोगाः यथा तथं दृश्यन्ते। वस्तुतः किं जातं, यदा संस्कृते परिष्कारः जातः अथवा आचार्येण महर्षिणा पाणिनिना यदा संस्कृतं कृतं, तदानीं बहवः वैदिकाः प्रयोगाः ततः निस्सारिताः, किन्तु ते सर्वेपि प्रयोगाः अद्यापि पाली भाषायां दृश्यन्ते। पुनश्च पाली संस्कृतयोः अत्यधिकं साम्यम् अस्ति। अहम् एकम् उदाहरणं वदामि। यथा बुद्धो विहरति इति यदि वयं पाली भाषायां वदामः, बुद्धो विहरति, संस्कृते यदि एतस्य एव वाक्यस्य यदि संस्कृतं कुर्मः, संस्कृतछायां कुर्मः चेत् बुद्धः विहरति अथवा संधि सहितं बुद्धो विहरति एवं भवति। तर्हि पाली भाषायामपि बुद्धो विहरति, संस्कृते अपि बुद्धो विहरति। संस्कृतज्ञः अस्ति, सः बहु सारल्येन पाली भाषां ज्ञातुं शक्नोति। बहवः ये पूर्वतनाः आचार्याः आसन्, यथा डी कोसाम्बी, भिक्षु जगदीश काश्यप, महापंडित राहुल सांकृत्यायन,
एते सर्वेपि आचार्याः संस्कृतज्ञाः मूलतः, किन्तु संस्कृतं पठित्वा एते बहु सारल्येन पालीभाषामपि ज्ञातवन्तः। एवं प्रकारेण उभयोः भाषयोः बहु साम्यमस्ति। पुनः संस्कृतज्ञाः पालिं ज्ञात्वा सम्यक् अभ्यस्य पालीभाषां पठितुं ज्ञातुं अनुसन्धानं कर्तुं शक्नुवन्ति। महोदय, भारतीय ज्ञान परंपरायां संस्कृत पाली प्राकृतानां स्रोतभाषात्वेन अंगीकारो भवति। पाली भाषायां कीदृशी भारतीय ज्ञान परंपरा व्यवस्था विद्यते? सत्यमस्ति इदं। प्राच्य भाषासु संस्कृतं पाली प्राकृत इति भाषात्रयं विद्यते। यत्र भारतीय ज्ञान परंपरा विद्यते तत्र च पाली भाषायां बहवः तादृशाः विषयाः सन्ति। त्रिपिटकस्तु तत्र वर्तते एव, किन्तु अत्र व्याकरणशास्त्रे बहवः ग्रन्थाः सन्ति। तत्र प्रस्थानत्रयं वर्तते। कच्यान व्याकरणसम्प्रदायः, मोग्गलान् व्याकरणसम्प्रदायः, पुनश्च सद्दन् इति व्याकरणसम्प्रदायः इति सम्प्रदायत्रयमस्ति। एतेषु त्रिषु अपि संप्रदायेषु प्रायः 150 ग्रन्थाः व्याकरणशास्त्रे एव रचिताः सन्ति। अत्र अलङ्कारशास्त्रीय ग्रन्थाः सन्ति, छन्दशास्त्रीय ग्रन्थाः सन्ति, उत्तोदय इत्यादयः। पुनश्च आयुर्विज्ञानसम्बद्धाः ग्रन्थाः लभ्यन्ते, यथा भेषज मंजूषा इत्यादयः। अतः अहं चिन्तयामि अत्र भारतीय ज्ञानपरम्परायाम् अस्याः भाषायाः अत्यधिकं महत्त्वम् अस्ति। अत्र च महान् ज्ञानराशिः लभ्यते इति। महोदय, पाली भाषायाः प्रसारः दक्षिण एशिया देशेषु वर्तते। तत्र पाली पाठ्यक्रमेषु बुद्धविहारेषु च पाठ्यते। भारतीयानां वैदेशिकानां च संस्थानाम् अनेन पाली विषयको कीदृशी शैक्षणिकी सांस्कृतिकी च सम्बद्धता भवितुमर्हति? इदं सत्यमस्ति। इदानीं संस्कृतेपि वयं वदामः वसुधैव कुटुम्बकम् इति। पाली माध्यमेन इदं कुटुम्बकं नूनमेव वयं फलीभूतं कर्तुं शक्नुमः। यतोहि दक्षिण एशिया देशेषु पाली भाषायाः प्रसारः जातः अस्ति। तत्र तु सातत्यं वर्तते। यथा किञ्चित् पूर्वं मया उक्तं, दक्षिण एशिया देशेषु पाली भाषायां बहवः ग्रन्थाः रचिताः सन्ति। तत्र पाली पाठ्यते अपि। अस्माकं देशे अपि शनैः पाली भाषायाः प्रसारः जायमानः अस्ति। यदि वयं परस्परं प्रयत्नेन पाण्डुलिपीनां प्रकाशनं कुर्मः, मिलित्वा शब्दकोशान् निर्मास्यामः, विविधान् च तादृशान् कार्यक्रमान् आयोजिष्यामः चेत् बहु नैकट्यम् आगमिष्यति एतेषु देशेषु। आचार्यवर्य, पाली भगवतो बुद्धस्य उपदेशस्य भाषा अस्ति, तस्मात् सर्वत्र समाद्रियते। किं भविष्यति काले पाली संवर्धनेन बुद्धशिक्षाः प्रचारिताः भविष्यन्ति वा? इदं सत्यमस्ति। भगवतो बुद्धस्य शिक्षाः मूलतः पाली भाषायां विद्यन्ते। यतोहि भगवता अस्यामेव भाषायाम् उपदेशः प्रदत्तः आसीत्। इयं च भाषा पूर्वं मागधी इति उच्यते स्म। सा एव कालान्तरेण पाली इति जाता अस्ति। अधुना किम् अस्ति, तत्र विपश्यना विद्यायाः प्रचारः जायमानः अस्ति। अतः ये विपश्यना साधकाः सन्ति ते पाली भाषां पठितुम् इच्छन्ति। परस्परम् एवं भाषायाः प्रचारेण शिक्षाणां प्रचारः, शिक्षाणां प्रसारेण भाषायाः प्रसारः भविष्यति। आचार्यवर्य, भविष्यकाले अनेन शास्त्रीयभाषात्वप्रदानेन काः सम्भावनाः समुदिताः भवितुमर्हन्ति? भवद्भिः उत्तमः प्रश्नः पृष्टः। यत् एषा भाषा इदानीं पाली भाषा शास्त्रीयभाषा जाता अस्ति। अनेन भविष्यति काले केन्द्रीय पाली संस्थानम् उद्घाटितं भवेत्। अथ च मम मनसि सर्वदा भवति यत्
भारते सर्वेषुपि विश्वविद्यालयेषु यथा संस्कृतविभागाः सन्ति तद्वदेव पालिविभागाः अपि उद्घाटिताः भविष्यन्ति। एवमेव विद्यालयेषु अपि तत्र यदि केन्द्रीयविद्यालयेषु पालिविषयः कक्षा षष्ठतः आरम्भः भवति तर्हि देशे वृत्तीनां वर्धनं भविष्यति। बहवः शिक्षकाः भविष्यन्ति, प्राध्यापकाः भविष्यन्ति। अनेन अस्य विषयस्य संवर्धनं भविष्यति, प्रचारः भविष्यति, प्रसारः भविष्यति। एवं पालिवर्धनेन राष्ट्रस्य अपि वर्धनं भविष्यति इति। आचार्यवर्य, भवता अस्मत् कार्यक्रमाय समयः कल्पितः, तदर्थं वार्तावलीपक्षतः दूरदर्शनपरिवारपक्षतः भवते भूयो भूयो धन्यवादः। नमो नमः। धन्यवादाः भवद्भिः एवं समयः दत्तः, अवसरः प्रकल्पितः, तस्मात् अहं भवतां प्रति अपि बहून् धन्यवादान् कृतज्ञतां च प्रकटयामि। धन्यवादाः। नमो नमः। अहो, स्पष्टं हि अवगतं यत् पालीभाषायां रचितं गतं विशालसाहित्यं पालीभाषाज्ञानं विना नैव सम्भवम्। आम्, इत्येव धिया केन्द्रप्रशासनेन पालीभाषा शास्त्रीयभाषात्वेन सङ्घोषिता। देशाय भाषासाहित्यप्रियेभ्यः च महती उपलब्धिः एषा इति मन्ये। नूनं हि ऐतिहासिकः पदक्रमः एषः। वीक्षकाः एतेन सममेव अद्यतनः कार्यक्रमः अधुना अङ्कावसानं सङ्केतयति। ततः पूर्वं परं सुमधुरां सङ्गीतप्रस्तुतिम् इह सानन्दं शृण्वन्तु। भजे विशेष सुन्दरं समस्तपापखण्डनं स्वभक्तचित्तरञ्जनं सदैव राममद्वयं जटाकलापशोभितं समस्तपापनाशकं स्वभक्तभीतिभञ्जनं भजेह राममद्वयं। राम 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 राम। निजस्वरूपबोधकं कृपाकरं भवापहं समं शिवं निरञ्जनं भजेह राममद्वयं। सह प्रपञ्चकल्पितं यनामरूपवास्तवं निराकृतिं निरामयं भजेह राममद्वयं। राम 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 राम। समीक्षकाः, साहित्यप्रियाः च दर्शकाः, अद्यतनः कार्यक्रमः कथं हि आसीत् भवतां कृते मोदकरः सम्प्रेरकः इति अवश्यं सूचयन्तु। एतदर्थम् अधोलिखितं सङ्केतादिकं सन्धारयन्तु, अस्मान् च अधुना अनुज्ञापयन्तु। नान्या स्पृहा रघुपते हृदये स्मदीये, सत्यं वदामि च भवानखिलान्तरात्मा। भक्तिं प्रयच्छ रघुपुङ्गव निर्भरां मे, कामादिदोषरहितं कुरु मानसं च। नमो नमः। निष्प्रपन्न